चरकसंहिता सूत्रस्थानं त्रयोविंशोऽध्यायः सन्तर्पणीयः। अथातः सन्तर्पणीयमध्यायं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। सन्तर्पयति यः स्निग्धैर्मधुरैर्गुरुपिच्छिलैः नवान्नैर्नवमद्यैश्च मांसैश्चानूपवारिजैः गोरसैर्गौडिकैश्चान्नैः पैष्टिकैश्चातिमात्रशः चेष्टाद्वेषी दिवा स्वप्न शय्यासनसुखे रतः रोगास्तस्योपजायन्ते सन्तर्पणनिमित्तजाः प्रमेहपीडका कोठ कण्डूपाण्ड्वामयज्वराः कुष्ठान्यामप्रदोषाश्च मूत्रकृच्छ्रमरोचकः तन्द्राक्लैब्यमतिस्थौल्यमालस्यं गुरुगात्रता इन्द्रियस्रोतसाल्लेपो बुद्धेर्मोहः प्रमीलकः शोफाश्चैवं विधाश्चान्ये शीघ्रमप्रतिकुर्वतः शस्तमुल्लेखनं तत्र विरेको रक्तमोक्षणं व्यायामश्चोपवासश्च धूमाश्च स्वेदनानि च सक्षौद्रश्चाभयाप्राशः प्रायो रूक्षान्नसेवनं चूर्णप्रदेहा ये चोक्ताः कण्डूकोठविनाशनाः त्रिफलारग्वधं पाठां सप्तपर्णं सवत्सकं मुस्तं समदनं निम्बै जलेनोत्क्वथितं पिबेत् तेन मेहादयो यान्ति नाशमभ्यस्यतो ध्रुवं मात्राकालप्रयुक्तेन सन्तर्पणसमुत्थिताः मुस्तमारग्वधः पाठा त्रिफला देवदारु च स्वदंष्ट्राखदिरो निम्बो हरिद्रे त्वक्चवत्सकात् रसमेषायि यथा दोषं प्रातः प्रातः पिबन्नरः सन्तर्पणकृतैः सर्वैर्व्याधिभिः सम्प्रमुच्यते एभिश्चोद्वर्तनोद्घर्षस्नानयोगोपयोजितैः त्वग्दोषाः प्रशमय्यान्ति तथा स्नेहोपसंहितैः कुष्ठं गोमेदको हिङ्गु क्रौञ्चास्थित्र्यूषणं वचा वृषकैले स्वदंष्ट्रा च खराह्वा चाश्मभेदकः तक्रेण दधिमण्डेन बदराम्लरसेन वा मूत्रकृच्छ्रं प्रमेहै च पीतमेतद्व्यपोहति तक्राभयाप्रयोगैश्च त्रिफलायास्तथैव च अरिष्टानां प्रयोगैश्च यान्ति मेहादयः शमम् त्र्यूषणं त्रिफलाक्षौद्रं कृमिघ्नमजमोदकः मन्थोऽयं सक्तवस्तैलं हितो लोहोदकाप्लुतः व्योषं विडङ्गं शिग्रूणि त्रिफलाङ्कटुरोहिणीं बृहत्यौ द्वे हरिद्रे द्वे पाठामतिविषां स्थिराम् हिङ्गुकेबुकमूलानि यवानि धान्यचित्रकान् सौवर्चलमजाजी च हपुषायि चेति चूर्णयेत् चूर्णतैलघृतक्षौद्रभागाः स्युर्मानतः समाः सक्तूनां षोडशगुणो भागः सन्तर्पणं पिबेत् प्रयोगादस्य शाम्यन्ति रोगाः सन्तर्पणोत्थिताः प्रमेहा मूढवाताश्च कुष्ठान्यर्षांसि कामलाः प्लीहा पाण्ड्वामयः शोफो मूत्रकृच्छ्रमरोचकः हृद्रोगो राजयक्ष्मा च कासः श्वासो गलग्रहः कृमयो ग्रहणीदोषाः श्वैत्र्यं स्थौल्यमतीव च नराणां दीप्यते चाग्निः स्मृतिर्बुद्धिश्च वर्धते व्यायामनित्यो जीर्णाशी यवगोधूमभोजनः सन्तर्पणकृतैर्दोषैः स्थौल्यं मुक्त्वा विमुच्यते उक्तं सन्तर्पणोत्थानामपतर्पणमौषधं वक्ष्यन्ते सौषधाश्चोर्ध्वमपतर्पणजा गदाः देहाग्निबलवर्णौजः
शुक्रमांसपरीक्षयः ज्वरः कासानुबन्धश्च पार्श्वशूलमरोचकः श्रोत्रदौर्बल्यमुन्मादः प्रलापो हृदयव्यथा विण्मूत्रसंग्रहः शूलैर्जङ्घोरुत्रिकसंश्रयम् पर्वास्थिसन्धिभेदश्च ये चान्ये वातजागदाः ऊर्ध्ववातादयः सर्वे जायन्ते तेऽपतर्पणात् तेषां सन्तर्पणं तज्ज्ञैः पुनराख्यातमौषधं यत्तदात्वे समर्थं स्यादभ्यासे वा तदिष्यते सद्यः क्षीणो हि सद्यो वै तर्पणेनोपचीयते नर्ते सन्तर्पणाभ्यासाच्चिरक्षीणस्तु पुष्यति देहाग्निदोषभैषज्यमात्रा कालानुवर्तिना कार्यमत्वरमाणेन भेषजैचिरदुर्बले हिता मांसरसास्तस्मै पयांसि च घृतानि च स्नानानि बस्तयोऽभ्यङ्गास्तर्पणास्तर्पणाश्च ये ज्वरकासप्रसक्तानां कृशानां मूत्रकृच्छ्रिणां तृष्यतामूर्ध्ववातानां वक्ष्यन्ते तर्पणाहिताः शर्करापिप्पलीतैलघृतक्षौद्रैः समांशकैः सक्तुद्विगुणितो वृक्षस्तेषां मन्थः प्रशस्यते सक्तवो मदिराक्षौद्रं शर्करा चेति तर्पणं पिबेन्मारुतविण्मूत्रकफपित्तानुलोमनम् फाणितं सक्तवः सर्पिर्दधिमण्डोम्लकाञ्जिकं तर्पणं मूत्रकृच्छ्रघ्नमुदावर्तहरं पिबेत् मन्थः खर्जूरमृद्विका वृक्षाम्लाम्लीकदाडिमैः परूषकैः सामलकैर्युक्तो मद्यविकारनुत् स्वादुरम्लो जलकृतः सस्नेहो रूक्ष एव वा सद्यः सन्तर्पणो मन्थः स्थैर्यवर्णबलप्रदः तत्र श्लोकः सन्तर्पणोत्था ये रोगा ये चापतर्पणात् सन्तर्पणीये ते ध्याये सौषधाः परिकीर्तिताः इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने सन्तर्पणीयो नाम 23 अध्यायः।